श्री हनुमानष्टोत्तर शतनाम स्तोत्र। नारद उवाच। सर्वशास्त्रार्थ तत्त्वज्ञ सर्वदेव नमस्कृत यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापघ्नं श्रुत्वा धन्योऽस्मि पद्मज। इदानीं श्रोतुमिच्छामि लोकानां हितकाम्ययां वायोरंशावतरण माहात्म्यं सर्वकामदं वद मे विस्तराद् ब्रह्मन् देवगुह्यमनुत्तमम्। इति पृष्ठो नारदेन ब्रह्मा लोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परं प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने यच्छ्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा। ब्रह्मोवाच इदं रहस्यं पापघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन रमायै कथितं पुरा। रमा मामाह यद्दिव्यं तत्ते वक्ष्यामि नारद। इदं पवित्रं पापघ्नं श्रद्धया हृदि धारय। हनुमानञ्जना पुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः सूरिकेसरी नन्दनः। सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्राह्मणप्रियः। मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः। ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः। सीताशोकविनाशी च सिंहिका प्राणनाशकः। मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः। लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः। रामाङ्गुलिप्रदाता च सीताहर्षविवर्धनः। महारूपधरो दिव्यो यशोकवननाशकः। मन्त्रिपुत्रहरो वीरः पञ्चसेनाग्रमर्दनः। दशकण्ठसुतघ्नश्च ब्रह्मास्त्रवशगो व्ययः। दशास्यल्लापवरो लङ्कापुरविदाहकः। तीर्णाब्धिकपिराजश्च कपियूथप्ररञ्जकः। चूडामणिप्रदाता च श्रीवश्यः प्रियदर्शकः। कौपीनकुण्डलधरः कनकाङ्गदभूषणः। सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः। मुख्यप्राणो महावेगः शब्दशास्त्रविशारदः। बुद्धिमान् सर्वलोकेशः सुरेशो लोकरञ्जकः। लोकनाथो महादर्पः सर्वभूतभयापहः। रामवाहनरूपश्च सञ्जीवाचलभेदकः। कपीनां प्राणदाता च लक्ष्मणप्राणरक्षकः। रामपादसमीपस्थो लोहितास्यो महाहनुः। रामसन्देशकर्ता च भरतानन्दवर्धनः। रामाभिषेकलोकश्च रामकार्यधुरन्धरः। कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः। लाक्षाग्रहाद्विनिर्मुक्तो हिडिम्बासुरमर्दनः। धर्मानुजः पाण्डुपुत्रो धनञ्जय सहायवान्। बकासुरवधोद्युक्तां स्तदगामपरिरक्षकः। भिक्षाहाररतो नित्यं कुलालगृहमध्यगः। पाञ्चाल्युद्वाह सञ्जात सम्मोदो बहुकान्तिमान्। विराटनगरे गूढ चरः कीचकमर्दनः। दुर्योधननिहन्ता च जरासन्धिविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादिगजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धागमविभेत्ता च सांख्यशास्त्रस्य दूषकः द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगः पूर्णानन्दः पूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वायोश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे रामावतारजाताय हनुमद्रूपिणे नमः वासुदेवस्य भक्ताय भीमसेनाय ते नमः वेदव्यासमतोद्धार कर्त्रे पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः गुरुराजाय धन्याय कञ्चनेत्राय ते नमः दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे स्वान्तस्थवासुदेवाय सच्चित्ताय नमो नमः अज्ञानतिमिराकार्य व्यासशिष्याय ते नमः। अथा विवन्द्य पितरं ब्रह्माणं नारदो मुनिः परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन्। अष्टोत्तरशतं दिव्यं वायुसूनोर्महात्मनः यः पठेच्छ्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते। सर्वरोगविनिर्मुक्तः सर्वपापैर्न लिप्यते। राजवश्यं भवेन्नित्यं स्तोत्रस्यास्य प्रभावतः। भूतग्रहनिवृत्तिश्च प्रजावृद्धिश्च जायते। आयुरारोग्यमैश्वर्यं बलं कीर्तिं लभेत् पुमान्। यः पठेद्वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः स याति परमं पदम्। नारद उवाच सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृत यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापघ्नं श्रुत्वा धन्योऽस्मि पद्मज। इदानीं श्रोतुमिच्छामि लोकानां हितकाम्ययां वायोरंशावतरण माहात्म्यं सर्वकामदं वद मे विस्तराद् ब्रह्मन् देवगुह्यमनुत्तमम्। इति पृष्ठो नारदेन ब्रह्मा लोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परं प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने। यच्छ्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा। ब्रह्मोवाच इदं रहस्यं पापघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन रमायै कथितं पुरा। रमा मामाह यद्दिव्यं तत्ते वक्ष्यामि नारद। इदं पवित्रं पापघ्नं श्रद्धया हृदि धारय। हनुमानञ्जना पुत्रो वायुसूनुरमहाबलः रामदूतो हरिश्रेष्ठः सूरिकेसरी नन्दनः। सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्राह्मणप्रियः। मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः। ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः। सीताशोकविनाशी च सिंहिका प्राणनाशकः। मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः। लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः। रामाङ्गुलिप्रदाता च सीताहर्षविवर्धनः। महारूपधरो दिव्यो यशोकवननाशकः। मन्त्रिपुत्रहरो वीरः पञ्चसेनाग्रमर्दनः। दशकण्ठसुतघ्नश्च ब्रह्मास्त्रवशगो व्ययः। दशास्यल्लापवरो लङ्कापुरविदाहकः। तीर्णाब्धिकपिराजश्च कपियूथप्ररञ्जकः। चूडामणिप्रदाता च श्रीवश्यः प्रियदर्शकः। कौपीनकुण्डलधरः कनकाङ्गदभूषणः। सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः। मुख्यप्राणो महावेगः शब्दशास्त्रविशारदः। बुद्धिमान् सर्वलोकेशः सुरेशो लोकरञ्जकः। लोकनाथो महादर्पः सर्वभूतभयापहः। रामवाहनरूपश्च सञ्जीवाचलभेदकः। कपीनां प्राणदाता च लक्ष्मणप्राणरक्षकः। रामपादसमीपस्थो लोहितास्यो महाहनुः। रामसन्देशकर्ता च भरतानन्दवर्धनः। रामाभिषेकलोकश्च रामकार्यधुरन्धरः। कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः। लाक्षाग्रहाद्विनिर्मुक्तो हिडिम्बासुरमर्दनः। धर्मानुजः पाण्डुपुत्रो धनञ्जयसहायवान्। बकासुरवधोद्युक्तां स्तदगामपरिरक्षकः। भिक्षाहाररतो नित्यं कुलालगृहमध्यगः। पाञ्चाल्युद्वाहसञ्जात सम्मोदो बहुकान्तिमान्। विराटनगरे गूढ चरः कीचकमर्दनः। दुर्योधननिहन्ता च जरासन्धिविमर्दनः। सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः। पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः। दुर्वादिगजसिंहस्य तर्कशास्त्रस्य खण्डकः। बौद्धागमविभेत्ता च सांख्यशास्त्रस्य दूषकः। द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगः। पूर्णानन्दः पूर्णसत्त्वः पूर्णवैराग्यसागरः। इति श्रुत्वा नारदस्तु वायोश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे। रामावतारजाताय हनुमद्रूपिणे नमः। वासुदेवस्य भक्ताय भीमसेनाय ते नमः। वेदव्यासमतोद्धारं कर्त्रे पूर्णसुखाय च। दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः। गुरुराजाय धन्याय कञ्चनेत्राय ते नमः। दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे। स्वान्तस्थ वासुदेवाय सच्चित्ताय नमो नमः। अज्ञानतिमिराकार्य व्यासशिष्याय ते नमः। अथाभिवन्द्य पितरं ब्रह्माणं नारदो मुनिः। परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन्। अष्टोत्तरशतं दिव्यं वायुसूनोर्महात्मनः। यः पठेच्छ्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते। सर्वरोगविनिर्मुक्तः सर्वपापैर्न लिप्यते। राजवश्यं भवेन्नित्यं स्तोत्रस्यास्य प्रभावतः। भूतग्रहनिवृत्तिश्च प्रजावृद्धिश्च जायते। आयुरारोग्यमैश्वर्यं बलं कीर्तिं लभेत् पुमान्। यः पठेद्वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः स याति परमं पदम्। नारद उवाच सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृत यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापघ्नं श्रुत्वा धन्योऽस्मि पद्मज। इदानीं श्रोतुमिच्छामि लोकानां हितकाम्ययां वायोरंशावतरण माहात्म्यं सर्वकामदं वद मे विस्तराद् ब्रह्मन् देवगुह्यमनुत्तमम्। इति पृष्ठो नारदेन ब्रह्मा लोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परं प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने यच्छ्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा। ब्रह्मोवाच इदं रहस्यं पापघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन रमायै कथितं पुरा। रमा मामाह यद्दिव्यं तत्ते वक्ष्यामि नारद। इदं पवित्रं पापघ्नं श्रद्धया हृदि धारय। हनुमानञ्जना पुत्रो वायुसूनुर्महाबलः रामदूतो हरिश्रेष्ठः सूरिकेसरी नन्दनः। सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्राह्मणप्रियः मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः सीताशोकविनाशी च सिंहिका प्राणनाशकः मैनाकगर्वभङ्गश्च छायाग्रहनिवारकः लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः रामाङ्गुलिप्रदाता च सीताहर्षविवर्धनः महारूपधरो दिव्यो यशोकवननाशकः मन्त्रिपुत्रहरो वीरः पञ्चसेनाग्रमर्दनः दशकण्ठसुतघ्नश्च ब्रह्मास्त्रवशगो व्ययः दशास्यल्लापवरो लङ्कापुरविदाहकः तीर्णाब्धिकपिराजश्च कपियूथप्ररञ्जकः चूडामणिप्रदाता च श्रीवश्यः प्रियदर्शकः कौपीनकुण्डलधरः कनकाङ्गदभूषणः सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः मुख्यप्राणो महावेगः शब्दशास्त्रविशारदः बुद्धिमान् सर्वलोकेशः सुरेशो लोकरञ्जकः लोकनाथो महादर्पः सर्वभूतभयापहः रामवाहनरूपश्च सञ्जीवाचलभेदकः कपीनां प्राणदाता च लक्ष्मणप्राणरक्षकः रामपादसमीपस्थो लोहितास्यो महाहनुः रामसन्देशकर्ता च भरतानन्दवर्धनः रामाभिषेकलोकश्च रामकार्यधुरन्धरः कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः लाक्षाग्रहाद्विनिर्मुक्तो हिडिम्बासुरमर्दनः धर्मानुजः पाण्डुपुत्रो धनञ्जयसहायवान् बकासुरवधोद्युक्तां स्तदगामपरिरक्षकः भिक्षाहाररतो नित्यं कुलालगृहमध्यगः पाञ्चाल्युद्वाहसञ्जात सम्मोदो बहुकान्तिमान् विराटनगरे गूढ। चरः कीचकमर्दनः दुर्योधननिहन्ता च जरासन्धिविमर्दनः सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः दुर्वादिगजसिंहस्य तर्कशास्त्रस्य खण्डकः बौद्धागमविभेत्ता च सांख्यशास्त्रस्य दूषकः द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगः पूर्णानन्दः पूर्णसत्त्वः पूर्णवैराग्यसागरः इति श्रुत्वा नारदस्तु वायोश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे। रामावतारजाताय हनुमद्रूपिणे नमः। वासुदेवस्य भक्ताय भीमसेनाय ते नमः। वेदव्यासमतोद्धारं कर्त्रे पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः। गुरुराजाय धन्याय कञ्चनेत्राय ते नमः। दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे। स्वान्तस्थवासुदेवाय सच्चित्ताय नमो नमः। अज्ञानतिमिराकार्य व्यासशिष्याय ते नमः। अथाभिवन्द्य पितरं ब्रह्माणं नारदो मुनिः परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन्। अष्टोत्तरशतं दिव्यं वायुसूनोर्महात्मनः यः पठेच्छ्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते। सर्वरोगविनिर्मुक्तः सर्वपापैर्न लिप्यते। राजवश्यं भवेन्नित्यं स्तोत्रस्यास्य प्रभावतः। भूतग्रहनिवृत्तिश्च प्रजावृद्धिश्च जायते। आयुरारोग्यमैश्वर्यं बलं कीर्तिं लभेत् पुमान्। यः पठेद्वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः स याति परमं पदम्। नारद उवाच। सर्वशास्त्रार्थतत्त्वज्ञ सर्वदेव नमस्कृत यत्त्वया कथितं पूर्वं रामचन्द्रेण धीमता स्तोत्रं समस्तपापघ्नं श्रुत्वा धन्योऽस्मि पद्मज। इदानीं श्रोतुमिच्छामि लोकानां हितकाम्ययां वायोरंशावतरण माहात्म्यं सर्वकामदं वद मे विस्तराद् ब्रह्मन् देवगुह्यमनुत्तमम्। इति पृष्ठो नारदेन ब्रह्मालोकपितामहः नमस्कृत्य जगन्नाथं लक्ष्मीकान्तं परात्परं प्रोवाच वायोर्माहात्म्यं नारदाय महात्मने। यच्छ्रुत्वा सर्वसौभाग्यं प्राप्नुवन्ति जनाः सदा। ब्रह्मोवाच। इदं रहस्यं पापघ्नं वायोरष्टोत्तरं शतं विष्णुना लोकनाथेन रमायै कथितं पुरा। रमा मामाह यद्दिव्यं तत्ते वक्ष्यामि नारद। इदं पवित्रं पापघ्नं श्रद्धया हृदि धारय। हनुमानञ्जना पुत्रो वायुसूनुरमहाबलः रामदूतो हरिश्रेष्ठः सूरिकेसरी नन्दनः। सूर्यश्रेष्ठो महाकायो वज्री वज्रप्रहारवान् महासत्त्वो महारूपो ब्रह्मण्यो ब्राह्मणप्रियः। मुख्यप्राणो महाभीमः पूर्णप्रज्ञो महागुरुः। ब्रह्मचारी वृक्षधरः पुण्यः श्रीरामकिङ्करः। सीताशोकविनाशी च सिंहिका प्राणनाशकः। मेनाकगर्वभङ्गश्च छायाग्रहनिवारकः। लङ्कामोक्षप्रदो देवः सीतामार्गणतत्परः। रामाङ्गुलिप्रदाता च सीताहर्षविवर्धनः। महारूपधरो दिव्यो यशोकवननाशकः। मन्त्रिपुत्रहरो वीरः पञ्चसेनाग्रमर्दनः। दशकण्ठसुतघ्नश्च ब्रह्मास्त्रवशगो व्ययः। दशास्यल्लापवरो लङ्कापुरविदाहकः। तीर्णाब्धिकपिराजश्च कपियूथप्ररञ्जकः। चूडामणिप्रदाता च श्रीवश्यः प्रियदर्शकः। कौपीनकुण्डलधरः कनकाङ्गदभूषणः। सर्वशास्त्रसुसम्पन्नः सर्वज्ञो ज्ञानदोत्तमः। मुख्यप्राणो महावेगः शब्दशास्त्रविशारदः। बुद्धिमान् सर्वलोकेशः सुरेशो लोकरञ्जकः। लोकनाथो महादर्पः सर्वभूतभयापहः। रामवाहनरूपश्च सञ्जीवाचलभेदकः। कपीनां प्राणदाता च लक्ष्मणप्राणरक्षकः। रामपादसमीपस्थो लोहितास्यो महाहनुः। रामसन्देशकर्ता च भरतानन्दवर्धनः। रामाभिषेकलोकश्च रामकार्यधुरन्धरः। कुन्तीगर्भसमुत्पन्नो भीमो भीमपराक्रमः। लाक्षाग्रहाद्विनिर्मुक्तो हिडिम्बासुरमर्दनः। धर्मानुजः पाण्डुपुत्रो धनञ्जयसहायवान्। बकासुरवधोद्युक्तां स्तदगामपरिरक्षकः। भिक्षाहाररतो नित्यं कुलालगृहमध्यगः। पाञ्चाल्युद्वाहसञ्जात सम्मोदो बहुकान्तिमान्। विराटनगरे गूढ चरः कीचकमर्दनः। दुर्योधननिहन्ता च जरासन्धिविमर्दनः। सौगन्धिकापहर्ता च द्रौपदी प्राणवल्लभः। पूर्णबोधो व्यासशिष्यो यतिरूपो महामतिः। दुर्वादिगजसिंहस्य तर्कशास्त्रस्य खण्डकः। बौद्धागमविभेत्ता च सांख्यशास्त्रस्य दूषकः। द्वैतशास्त्रप्रणेता च वेदव्यासमतानुगः। पूर्णानन्दः पूर्णसत्त्वः पूर्णवैराग्यसागरः। इति श्रुत्वा नारदस्तु वायोश्चरितमद्भुतं मुदा परमया युक्तः स्तोतुं समुपचक्रमे। रामावतारजाताय हनुमद्रूपिणे नमः। वासुदेवस्य भक्ताय भीमसेनाय ते नमः। वेदव्यासमतोद्धारं कर्त्रे पूर्णसुखाय च दुर्वादिध्वान्तचन्द्राय पूर्णबोधाय ते नमः। गुरुराजाय धन्याय कञ्चनेत्राय ते नमः। दिव्यरूपाय शान्ताय नमस्ते यतिरूपिणे। स्वान्तस्थ वासुदेवाय सच्चित्ताय नमो नमः। अज्ञानतिमिराकार्य व्यासशिष्याय ते नमः। अथाभिवन्द्य पितरं ब्रह्माणं नारदो मुनिः परिक्रम्य विनिर्यातो वासुदेवं हरिं स्मरन्। अष्टोत्तरशतं दिव्यं वायुसूनोर्महात्मनः यः पठेच्छ्रद्धया नित्यं सर्वबन्धात् प्रमुच्यते। सर्वरोगविनिर्मुक्तः सर्वपापैर्न लिप्यते। राजवश्यं भवेन्नित्यं स्तोत्रस्यास्य प्रभावतः। भूतग्रहनिवृत्तिश्च प्रजावृद्धिश्च जायते। आयुरारोग्यमैश्वर्यं बलं कीर्तिं लभेत् पुमान्। यः पठेद्वायुचरितं भक्त्या परमया युतः सर्वज्ञानसमायुक्तः स याति परमं पदम्।